एतस्मिन् वै वा एतस्मिन् वा एते वा एतस्मिन् वा एते वै वा एते श्रिता एते वै वा एते श्रिता एते श्रिता एतस्मिन् श्रिता एते श्रिता एतस्मिन् श्रिता एतस्मिन् प्रतिष्ठिता एतस्मिन् श्रिता एतस्मिन् प्रतिष्ठिता एतस्मिन् प्रतिष्ठिता यो यः प्रतिष्ठिता एतस्मिन् प्रतिष्ठितायः यो यः प्रतिष्ठिताय एवमेवं यः प्रतिष्ठिताय एवं प्रतिष्ठिता इति प्रतिष्ठिताः एवमेवं यो य एवं वेद वेदैवं यो य एवं वेद वेदैवमेवं वेदैतस्मिन् वेदैवमेवं वेदैतस्मिन् वेदैतस्मिन् वेद वेदैतस्मिन्नेवैतस्मिन् वेद वेदैतस्मिन्नेव एतस्मिन्नेव श्रयते एवैतस्मिन्नेव श्रयते श्रयत एवैव श्रयत एतस्मिन् श्रयत एवैव श्रयत एतस्मिन् श्रयते एतस्मिन् प्रति प्रत्येतस्मिन् श्रयते एतस्मिन् प्रति प्रत्येतस्मिन् प्रतिष्ठति प्रत्येतस्मिन् प्रतिष्ठति प्रतिष्ठति यस्मिन्नश्वो यस्मिन्नश्व आलभ्यते यस्मिन्नश्व आलभ्यते अश्व आलभ्यते श्वश्व आलभ्यते द्वादश आलभ्यते श्वश्व आलभ्यते द्वादश आलभ्यते द्वादश मासा द्वादश आलभ्यते द्वादश मासा आलभ्यत इत्यालभ्यते द्वादश मासा द्वादश मासाः पंच मासा द्वादश मासाः पंच मासाः पंचर्तव ऋतवः पंच मासाः पंचर्तवः पंचर्तवस्त्रय ऋतवः पंचर्तवस्त्रयः ऋतवस्त्रय इमे त्रय ऋतवस्त्रय इमे इमे लोका इमे त्रयस्त्रय इमे लोका इमे लोका असावसौ लोका इमे लोका असौ असावसौ लोका असावादित्योऽसौ लोका असावादित्यो सावसावादित्य एकविंश आदित्यो एकविंश आदित्य एकविंश आदित्य एकविंश एष एकविंश आदित्य एकविंश एकविंश एष प्रजापतिरेष एकविंश एष प्रजापतिः एष प्रजापतिरेष एष प्रजापतिः प्राजापत्यः प्रजापतिरेष एष प्रजापतिः प्राजापत्यः श्वोश्व प्राजापत्योश्व प्रजापतिरिति प्रजापतिः प्राजापत्योश्व प्राजापत्योश्वस्तन्तमश्व प्राजापत्योश्वस्त प्राजापत्य इति प्राजापत्यः स्वस्तन्तमश्वोश्वस्तमेवैव तमश्वोश्वस्तमेव तमेव साक्षादेव तन्तमेव साक्षादेवैव साक्षादृघ्नोति साक्षादेवैव साक्षादृघ्नोति साक्षादृघ्नोति शक्परयरुध्नोति साक्षादृघ्नोति शक्परयः साक्षादिति साक्षादृघ्नोति शक्परयरुध्नोति शक्परयः पृष्ठं शक्परयरुध्नोति शक्परयः पृष्ठं पृष्ठगुं शक्परयः पृष्ठं भवन्ति पृष्ठगुं शक्परयः पृष्ठं भवन्ति
पृष्ठं पृष्ठं भवन्त्यन्यदन्यदन्यदन्यद् भवन्ति पृष्ठं पृष्ठं भवन्त्यन्यदन्यत् भवन्ति भवन्त्यन्यदन्यच्छन्दश्छन्दोऽन्यदन्यद् भवन्ति भवन्त्यन्यदन्यच्छन्दः अन्यदन्यच्छन्दश्छन्दोऽन्यदन्यदन्यच्छन्दोऽन्ये छन्दोऽन्यदन्यदन्यदन्यच्छन्दोऽन्ये छन्दोऽन्ये छन्दश्छन्दोऽन्ये वै वा अन्ये छन्दश्छन्दोऽन्ये वै अन्ये वै वा अन्ये वा एते वा अन्ये वा एते अन्ये इत्यन्ये अन्ये एते वै वा एते पशव एते वै वा एते पशवः पशव एते पशव आ पशव एते पशव आ पशव लभ्यन्ते लभ्यन्त आ पशव लभ्यन्ते लभ्यन्त उतोत लभ्यन्त लभ्यन्त उता लभ्यन्ते लभ्यन्त उदेवे भोत लभ्यन्ते लभ्यन्त उदेव उदेवे भोतो देव ग्राम्या ग्राम्या इवोतो देव ग्राम्याः ग्राम्या इवेव ग्राम्या उदोद ग्राम्या इवेव ग्राम्या उदा ग्राम्या उतोद ग्राम्या ग्राम्या उतेवे भोत ग्राम्या ग्राम्या उतेवा उदेवे भोतो देवारण्या आरण्या इवोतो देवारण्या आरण्या इवेवारण्या यद्यदारण्या इवेवारण्या यद् आरण्या यद्यदारण्या आरण्या यच्छक्परयो यदारण्या आरण्या यच्छक्परयः षक्परयो यद्यच्छक्परयः पृष्ठं पृष्ठगं षक्परयो यद्यच्छक्परयः पृष्ठं पृष्ठं पृष्ठगं षक्परयः पृष्ठं भवन्ति पृष्ठगं षक्परयः पृष्ठं भवन्ति पृष्ठं भवन्त्यश्वस्य भवन्ति पृष्ठं भवन्त्यश्वस्य भवन्त्यश्वस्य सर्वत्वाय सर्वत्वायाश्वस्य भवन्त्यश्वस्य सर्वत्वाय सर्वत्वायाश्वस्याश्वस्य सर्वत्वाय पार्थुरश्मं सर्वत्वायाश्वस्याश्वस्य सर्वत्वाय पार्थुरश्मं सर्वत्वाय पार्थुरश्मं सर्वत्वाय पार्थुरश्मं ब्रह्मसामं पार्थुरश्मं सर्वत्वाय पार्थुरश्मं ब्रह्मसामं सर्वत्वायेति सर्वत्वाया पार्थुरश्मं ब्रह्मसामं पार्थुरश्मं ब्रह्मसामं भवति ब्रह्मसामं पार्थुरश्मं ब्रह्मसामं भवति पार्थुरश्ममिति पार्थुरश्मं ब्रह्मसामं भवति ब्रह्मसामं भवति रश्मिना भवति ब्रह्मसामं भवति रश्मिना ब्रह्मसाममिति ब्रह्मसामं भवति रश्मिना भवति रश्मिना वै रश्मिना भवति रश्मिना वै रश्मिना वा अश्वो वै रश्मिना वा अश्वः अश्वो वै वा अश्वो यतो अश्वो वै वा अश्वो यतः अश्वो यत ईश्वरो यतो अश्वो यत ईश्वरः स्युस्ते दे स्युस्त एकविंशतिरात्रमेकविंशतिरात्रं दे स्युस्त एकविंशतिरात्रमेकविंशतिरात्रं ते एकविंशतिरात्रमासीरन्नासीरन्नेकविंशतिरात्रं ते एकविंशतिरात्रमासीरन्नासीरन्नेकविंशतिरात्रमेकविंशतिरात्रमासीरन् द्वादशासीरन्नेकविंशतिरात्रमेकविंशतिरात्रमासीरन् एकविंशतिरात्रमित्येकविंशतिरात्रम् आसीरन् द्वादशासीरन्नासीरन् द्वादशमासा द्वादशासीरन्नासीरन् द्वादशमासा द्वादशमासाः पञ्चमासाः द्वादशमासाः पञ्चमासाः पञ्चर्तव
ऋतवः पञ्च पञ्चर्तवस्त्रयस्त्रय ऋतवः पञ्च पञ्चर्तवस्त्रयः त्रय इमे त्रय इमे इमे त्रयस्त्रय इमे लोका इमे त्रयस्त्रय इमे लोकाः लोका इमे लोका असावसौ लोका इमे लोका असौ लोका असावसौ लोका असावादित्य आदित्योऽसौ लोका असावादित्यः आदित्यो सावसावादित्य एक विगुंश आदित्यो सावसावादित्य एक विगुंशः आदित्य एक विगुंश आदित्य एक विगुंश एतावन्त एक विगुंश आदित्य एक विगुंश एतावन्तः एक विगुंश एतावन्त एक विगुंश एतावन्तो वै एतावन्त एक विगुंश एतावन्तो वै एक विगुंश इत्येक विगुंशः एतावन्तो वै एतावन्तो वै देवलोका वा एतावन्तो वै देवलोका वै देवलोकास्तेषु देवलोका वै देवलोकास्तेषु देवलोकास्तेषु देवलोकास्तेष्वेवैव तेषु देवलोकास्तेष्वेव देवलोका इति देवलोकाः तेष्वेवैव तेष्वेव यथा पूर्वमेव तेषु तेष्वेव यथा पूर्वम् एव यथा पूर्वमेवैव यथा पूर्वं प्रति यथा पूर्वमेवैव यथा पूर्वं प्रति यथा पूर्वं प्रति तिष्ठन्ति प्रति यथा पूर्वं प्रति तिष्ठन्ति यथा पूर्वं तिष्ठन्ति प्रति यथा वसौ तिष्ठन्ति प्रति तिष्ठन्त्यसौ तिष्ठन्त्यसावसौ तिष्ठन्त्यसावादित्य आदित्योऽसौ तिष्ठन्त्यसावादित्यः आदित्यो सावसावादित्यो ननादित्यो सावसावादित्यो आदित्यो ननादित्य आदित्यो न विविनादित्य आदित्यो न विविननव्यरोचत विव्यरोचत ससो रोचत विव्यरोचत सः स प्रजापतिं गुंसो रोचत स प्रजापतिं स प्रजापतिमुपोप प्रजापतिगुंस स प्रजापतिमुपाधावदुप प्रजापतिमिति प्रजापतिम् तस्मै अधावत्तस्मा एतमेतं तस्मा अधावदधावत्तस्मा एतम् एतमेकविंशतिरात्रमेतं तस्मै एतमेकविंशतिरात्रमेतमेकविंशतिरात्रं प्रप्रैकविंशतिरात्रमेतमेकविंशतिरात्रं एकविंशतिरात्रं प्रप्रैकविंशतिरात्रमेकविंशतिरात्रं प्रायच्छत यच्छत्प्रैकविंशतिरात्रमेकविंशतिरात्रं प्रायच्छत एकविंशतिरात्रमित्येकविंशतिरात्रं प्रायच्छत